जय श्रीराम। जय बजरंगबली। बंधुगण, प्रत्येक मनीषर किछि ना किछि इच्छा निहाती थाए। सेही इच्छा बड़ होउ किंबा छोट इच्छाटी हेउ बहु जल्दी पूरण हेउ बोली समस्ते चाहती। ठीक सेहीपरि आपणकर किछि मनस्कामना रही जाइछि, पूरण हेबा पई डेरी हेउथाए। तेबे जेते बड़ मनस्कामना हेउना काहेकि ଏହି ମନ୍ତ୍ରଟିକୁ ଶୁଣିବା ମାତ୍ରକେ ମନସ୍କାମନା ପୂରଣ ହେବାକୁ ଲାଗିବ। କାରଣ ଏହି ଚମତ୍କାରୀ ମନ୍ତ୍ରଟି ହେଲା ପ୍ରଭୁ ହନୁମାନଙ୍କର। ଏହା ହେଉଛି ଅତି ଶକ୍ତିଶାଳୀ ମନ୍ତ୍ର। ଆପଣ ଯଦି ପ୍ରଭୁ ବଜରଙ୍ଗବାଲୀଙ୍କୁ ବିଶ୍ୱାସ କରୁଥାନ୍ତି ଓ ଭକ୍ତି କରୁଥାନ୍ତି, ତେବେ ମନ୍ତ୍ରଟିକୁ ଶେଷ ଯାଏ ଶୁଣନ୍ତୁ। ଆପଣଙ୍କର ଇଚ୍ଛା ସଙ୍ଗେ ସଙ୍ଗେ ପୂର୍ଣ୍ଣ ହେବାକୁ ଲାଗିବ। ଆପଣଙ୍କ ମନରେ ଭକ୍ତି ରଖି ଏହି ମନ୍ତ୍ରଟିକୁ ଶୁଣନ୍ତୁ କିମ୍ବା 108 ଥର ଜପ ମଧ୍ୟ କରିପାରିବେ। ଏବେ ଏହି ମନ୍ତ୍ରଟିକୁ ଶୁଣନ୍ତୁ। ଓಂ ୟୁଥମୁଖଂ ରାମଦୂତଂ ହନୁମତେ ମାଂ ସୁଖିନଃ ଧନେନ୍ ଚ ଶରଣଂ ପ୍ରପଦେ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ ಯೂಥಮುಖಂ ರಾಮದೂತಂ ಹನುಮತೆ ಮಾಂ ಸುಖಿನಃ ಧನೆನ್ ಚ ತ್ವಂ ಶರಣಂ ಪ್ರಪದೇ। ಓಂ
युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं
शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युधमुखं
रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ युथमुखं रामदूतं हनुमते मां सुखिनः धनं च त्वं शरणं प्रपदे। ॐ
यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये। ॐ यूथमुखं रामदूतं हनुमते मां सुखिनः धनेन च त्वं शरणं प्रपद्ये।